मंगलवार के दिन इस मंगल स्तोत्र का पाठ करने या पाठ उच्चारण को सुनते ही कर्ज का बोझ कम होने लगेगा, क्योंकि इस स्तोत्र को ऋण मोचक मंगल स्तोत्र के नाम से जाना जाता है। भक्तों, ज्योतिष शास्त्र में मंगल ग्रह को कर्ज का कारक माना गया है। इसका मतलब यह है कि जिस व्यक्ति की कुंडली में मंगल अच्छी स्थिति में होगा, वह बड़े से बड़ा लोन को भी चुका देगा, और जिसकी कुंडली में मंगल बुरी स्थिति में होगा, उस व्यक्ति से राशन का भी कर्ज चुकाना मुश्किल हो जाता है। भक्तों, यदि आपके ऊपर कोई बहुत बड़ा कर्ज है जिसे चुकाने में आपको कठिनाई हो रही है, तो आपको ऋण मोचक मंगल स्तोत्र का पाठ करना चाहिए या पाठ उच्चारण को लगातार 21 दिन तक 9 बार या 21 बार श्रवण करना चाहिए। इस ऋण मोचक मंगल स्तोत्र पाठ को सुनने के बाद धीरे धीरे आपका मंगल ग्रह मजबूत होगा और आपको कर्ज चुकाने में आसानी होगी। भक्तों, मान्यता है कि मंगलवार के दिन 9 बार या 21 बार इस मंगल स्तोत्र का पाठ करने वाले या सुनने वाले व्यक्ति हमेशा कर्ज मुक्त रहते हैं। अब मैं इस स्तोत्र का पाठ पूरे 21 बार करने जा रहा हूं। मंगल स्तोत्र पाठ उच्चारण को सुनते समय हनुमान जी और मंगल देव का स्मरण और कर्ज से मुक्ति पाने की विनती करते हुए स्तोत्र पाठ उच्चारण को अंत तक जरूर सुने। भक्तों, शास्त्रों के अनुसार इस मंगल स्तोत्र को सुनने वाले व्यक्ति को कर्ज मुक्ति का चमत्कार बहुत जल्द देखने को मिलता है। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकाम विरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः दृष्टे कर्ता अभर्ता च सर्वकाम फलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति पचे अंगारको महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष ऋणमासु विनाशय ऋणरोगादि दरिद्रं ये चान्ये चापमृत्यवः भयकलेषु मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि 12 श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो धनदो युवा। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकाम विरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः दृष्टे कर्ता अभर्ता च सर्वकाम फलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति पचे अंगारको महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष ऋणमासु विनाशय ऋणरोगादि दरिद्रं ये चान्ये चापमृत्यवः भयकलेषु मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां
मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः दृष्टे कर्ता अभर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति क्वचे अंगारको महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष ऋणमासु विनाशय ऋणरोगादिदरिद्रं ये चान्ये चापमृत्यवः भयकलेषु मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः दृष्टे कर्ता अभर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति क्वचे अंगारको महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष ऋणमासु विनाशय ऋणरोगादिदरिद्रं ये चान्ये चापमृत्यवः भयकलेषु मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः दृष्टे कर्ता अभर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्
स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष मृडमासु विनाशय ऋणरोगादि दरिद्रं ये चान्ये चापमृत्यवः भयकलेश मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति परो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारक दृष्टे कर्ता अफर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायति तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष मृडमासु विनाशय ऋणरोगादि दरिद्रं ये चान्ये चापमृत्यवः भयकलेश मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति परो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारक दृष्टे कर्ता अफर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायति तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष मृडमासु विनाशय ऋणरोगादि दरिद्रं ये चान्ये चापमृत्यवः भयकलेश मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति परो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः
अंगारको यमश्चैव सर्वरोगापहारकः दृष्टे कर्ता अभर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् उमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति पचेत् अंगारक महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष मृडमासु विनाशय ऋणरोगादि दरिद्रं ये चान्ये चापमृत्यवः भयकलेश मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा येन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः दृष्टे कर्ता अभर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् उमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति पचेत् अंगारक महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष मृडमासु विनाशय ऋणरोगादि दरिद्रं ये चान्ये चापमृत्यवः भयकलेश मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा येन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः दृष्टे कर्ता अभर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् उमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति पचेत् अंगारक महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष मृडमासु विनाशय ऋणरोगादि दरिद्रं ये चान्ये चापमृत्यवः भयकलेश मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा येन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो धनदो युवा
मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारक दृष्टे कर्ता अभर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् उमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष ऋणमासु विनाशय ऋणरोगादि दरिद्रं ये चान्ये चापमृत्यवः भयकलेश मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति परो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारक दृष्टे कर्ता अभर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् उमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष ऋणमासु विनाशय ऋणरोगादि दरिद्रं ये चान्ये चापमृत्यवः भयकलेश मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति परो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारक दृष्टे कर्ता अभर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् उमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष ऋणमासु विनाशय ऋणरोगादि दरिद्रं ये चान्ये चापमृत्यवः भयकलेश मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां
मनुष्याणां तु का कथा येन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारक दृष्टे कर्ता अफर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् उमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति क्वचे अंगारक महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष ऋणमासु विनाशय ऋणरोगादिदरिद्रं ये चान्ये चापमृत्यवः भयकलेश मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा येन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारक दृष्टे कर्ता अफर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् उमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति क्वचे अंगारक महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष ऋणमासु विनाशय ऋणरोगादिदरिद्रं ये चान्ये चापमृत्यवः भयकलेश मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा येन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति अपरो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारक दृष्टे कर्ता अफर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् उमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्
स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष दृढमासु विनाशय ऋणरोगादि दरिद्रं ये चान्ये चापमृत्यवः भयकलेश मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति परो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारक दृष्टे कर्ता अफर्ता च सर्वकाम फलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष दृढमासु विनाशय ऋणरोगादि दरिद्रं ये चान्ये चापमृत्यवः भयकलेश मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति परो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारक दृष्टे कर्ता अफर्ता च सर्वकाम फलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष दृढमासु विनाशय ऋणरोगादि दरिद्रं ये चान्ये चापमृत्यवः भयकलेश मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति परो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः
अंगारको यमश्चैव सर्वरोगापहारकः दृष्टे कर्ता अभर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायति तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् उमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष ऋणमासु विनाशय ऋणरोगादिदरिद्रं ये चान्ये चापमृत्यवः भयकलेश मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति परो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः दृष्टे कर्ता अभर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायति तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् उमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष ऋणमासु विनाशय ऋणरोगादिदरिद्रं ये चान्ये चापमृत्यवः भयकलेश मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति परो धनदो युवा मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदा स्थिरासनो महाकाय सर्वकामविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतितो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः दृष्टे कर्ता अभर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं च जायति तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभम् उमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा निर्भीः न तेषां भौमजा पीडा कल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल तां नमामि ममाशेष ऋणमासु विनाशय ऋणरोगादिदरिद्रं ये चान्ये चापमृत्यवः भयकलेश मनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदूरारा भोगमुक्तितात्मनः पुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चेशक विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयाततः एभि द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति परो धनदो युवा। अगर आप इस वीडियो से संतुष्ट हैं
और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को सुखमय बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करें। प्रभु की कृपा आपके ऊपर सदैव बनी रहेगी भक्तों। प्रभु आपके सभी कष्टों का निवारण भी अवश्य करेंगे।